शुक्रं वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते स्तोत्तमसन्मषम् पराशरात्मजं वन्दे शुककाकं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरं वाच किमेकम् दैवतं लोके किं वाप्येकम् परायणम् सुवन्तमचन्त प्राप्नुयुर्वाण वा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मो वाच जगत्प्रभुम् देव देवमनन्तम् पुरुषोत्तमम् सुवन्नाम सहस्रेण पुरुषस्त तमेव चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन्नमस्यम् शयजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्ष्यम् स्तुवन् नित्यम् भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूतभवद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरी काक्षम् सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूता भूतानाम् यो मे लिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रणयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि मानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि भक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टुप् तथा देवो भगवान् देवकी सुतः शुद्धवो बीजम् शक्तिर्देवकी नन्दनः कृतामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् विष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः धर इत्यत्र प्रथङ्गपाणिरक्षोभ्य इति नेत्रम् कृतामासामजस्वामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकार इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जनियोगः ज्ञानम् श्रीयोगङ्गस्प्रदेशे शुचि मणि विरचैकते मौक्तिकाना माला सुप्तासनस्य स्फटिक मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरि विरचितैर्मुक्तभीष वर्षैः आनन्दीन पुण्यादरिण गदा शङ्ख पाणि मुकुन्दः गुःपादौ यस्य नाभिर्वीरसुरनीलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वार्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रम् रं रम्यते तम् त्रिभुवन वपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्ताहारम् भुजरशयनं शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशं मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनं योगिभिध्यानगम्यम् वन्दे भव भयहरम् सर्वलोकैकनाथम् मेघश्यामम् कीतकौशेयवासम् श्रीवत्साङ्गं कस्तुभोद्भासिताङ्गम् पुण्योपेदम् पुण्डलीकाय द्राक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसि रुभेक्षणम् हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोत्तरी आसीनवम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षम् रुक्मिणी सत्यभामाभ्यां च हितं विश्वं विष्णुं नृषत्कारो भूतभव्यभवत् प्रभुः भूतदृग्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिव स्थानुर्भूतानिधिरव्ययः सम्भवो भव भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुराजित्य पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरोद्ध्रुवः अग्राशै शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणरप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराध्यकृतिरस्मवान् सुरेशः शरणम् शर्म विश्वरेकः प्रजा भवः अधः संवत्सरोव्यालप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः कृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनासक्त्य समात्मा संविदस्तमः अमोघ पुण्डरीकाक्षो वृष वृषाकृतिः रुद्रो बहु शिराभ्रुर्विश्वयो निःश्रुचि श्रवाः अमृत शाश्वतस्थानुर्वराोहो मह तपाः सर्वदः सर्वविद्वानुर्विश्वरवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदा द्विजः अनभो विजयोजेता विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनस्त्रांशु रमो हस्सुचिरूर्जितः अतीन्द्रः सङ्ग्रहस्सर्गो धृतात्मानि यमो यमः सेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर् महाद्युतिः अनिर्देश्य वपुश्रीमानहे आत्मा महादृभुति महे श्वासो मही भक्तः श्रीनिवासस्सङ्गतिः अनिरुद्धस्सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्सु गपाः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहत्सन्धाता सन्धिमान् स्थिरः अजो दुङ्गास्ता विश्रुदात्मा सुरा गुरुगुरुतमो धावत् सत्य सत्य पराक्रमः निमितो निमिट वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत् सहस्रपाद आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अगस्संवक्तकोगन्धिरहिरो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुक् विभुः तत्कर्ता सत्कृतस्साधु जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृचुजिः सिद्धार्थ सिद्धसङ्कल्पसिद्धिसिद्धि साधनः वृषा ब्रिशा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः मध्वनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्नी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिमिष्टप्रकाशनः ओजस्तेजोद्युतिजरप्रकाशात्मा प्रतापणः सिद्धस्पृष्टाक्षरो मन्त्रश्चन्द्राम् शुभास्कर द्युतिः अमृतांशुद्भवो भानुश्यधबिन्धुः सुरेश्वरः औषधम् जगतत्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामप्रदप्रभुः युगादिकृद्युगामत्तो नैकमायो महाशनः व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो शिष्टो विशिष्टश्चिष्टे तिखण्डीजघुषो शिष्ट वृषः क्रोधः क्रोध तत्र विश्वबाहुर्महीधरः अच्युतप्रतिथ प्राणप्राणदोगासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरनिन्दाक्षपद्मगर्भशरीरभृत् महद्भिवृद्धो वृद्धात्सा महाक्षोगरुडध्वजः अतुलश्शरभो भीमः समयज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मी वांसमितिञ्जयः तिक्षरोहितो मार्गो हेतुर्गामोदरस्थः महीधरो महाभागो वेगवानमिदाशनः उद्भवः क्षोभणो देवः श्रीगद्भक्तेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानस्संस्थानस्थानरोद्धुवः मो विरामो विरतो मार्गो मार्दो नेयोनयोनयः ने ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुषप्राणप्राणदप्रणवपृतुः चिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षयः ऋतुस्तु दश नकार परमेष्ठीपरिग्रह उग्रं वत्तरो दक्षो विश्रामो विश्वदक्षिणः रिस्तारस्थावरस्थानुप्रमाणम् बीजमव्ययम् अथो नो महाकोशो महाभोगो महाधनः अनिर्विन्यस्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्रने निर्नक्षत्रे क्षमः क्षामस्तमीहनः यज्ञ यज्ञो मेजश्च क्रतुसत्वं तदाङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तमम् सुव्रतस् सुमुखत् सूक्ष्म सुघोषस्तु खरस्व हृदि मनोहरोधिक्रोधो वीरबाहुर्विदारणः स्वापन स्ववचो व्यापीनैतात्मानैक कर्म हृदि वक्तरो वक्तलो वक्त्री रक्तभोधनेश्वरः धर्म कुब्धर्म कृधर्मी दल अक्षरमक्षरम् सहस्रांशुर्विधाता कृतलक्षणः गभस्ति मे निश्च सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्रो गोपतिर्गोप्ताज्ञानः सोमपोमृतसोक् पुरुदत्तमः विनयो जय सत्यसन्धो दासार्घस्सात्व सम्पतिः जीवो विनयिता साक्षी मुमुन्दो निरविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घ स्वाभाव्यो धिरामित्र प्रमोदनः आनन्दोनन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्गी दुष्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गो जिरकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनोः भगवान् बलहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहि गति सप्तमः दिवस्पृक् सर्वदृस्यातो वाचस्पतिरयो निजः कृतामाधापद्राम निर्वाणम् भेषयम् भृषज संन्यासवृक्षमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्ठा कुमुद गोहितो गोपदे गोक्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप प्राक्षेम शिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वनन्दो नन्दि ज्योतिर्गणेश्वरः विहिदात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अचुष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम् नोपितविक्रमः हा। कालनेमिनि हावीर शौरिशूरजनेश्वरः हा। त्रिलोकात्मा त्रिलोकेश केशवक्त्येशिहा हरिः कामदेवः कामपालः कामी काञ्च अनिर्देश्य वपुर्विष्णुवीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म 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 निवर्धनः ब्रह्म नि ब्राह्मणो ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाकतुं महायज्ञ महायज्ञो महाहविः महा संव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारण पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाहविः सज्जतिस्तत्कृतिस्तत्ता सद्भूतिस्तत्परायणः शूरसेनो वासुदेवः दत्पहा दत्पदो धृत्वा बुद्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शदानः एवो नैकस्थवीम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गली वीरधा वृषभः शून्यो धृता क्षीरजरश्चरः अमाने भारदो मान्यो लोक स्वामी त्रिलोकधृति सुमेधा मेघयो धन्यसत्यमेधाधराधरः तेनो वृषोद्युतिधरः सर्वशत्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गलाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावतो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतं तुस्तं सुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दर सुन्दो रक्तनाभः सुलोचनः अथो वाचन शृङ्गी जयन्तः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महादत्तो महाभूतो महानिधिः कुमुदकुन्द्रुन्द्र पद्यन्यपावनो निलः अमृदाजो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुमृतसिद्ध्यः शत्रुजिच्छत्रुतापनः यद्रोधो दुम् वरोश्चाणूरान्ध्रैषूदनः सहस्राश्चित् सप्त लिखु सप्तैः सप्तवाहनः अमूतिरन् गोचिन्त्यो भय हृद्भयनाशनः अनुबृहक्त शस्थूरो गुणुणो महान् अजदस्वधस्वास्य प्राग्वं शोभंशवर्धनः भारभित्तथितो योगी योगीश सर्वतामदः आश्रम श्रवण हाम सुपर्णो वायुवाहनः हा। धनुर्धरो धनुर्वेदो दण्डो सर्वसहो नियन्ता नियमो यमः सत्त्वत्विक सत्य सत्यधर्मपरायणः अभिप्रायप्रियाहोह प्रियकृत्रेतिवर्धनः विहाय स गदिज्योतिः सुरुचित्कुत भुग् विभुः कविर्विलोचनः सूर्य भुत सुखदो नैकजोऽग्रजः अनिर्विणस्तदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातमः स्वस्ति दः स्वति कृ स्वस्ति स्वस्ति भुक्त्वस्ति दक्षिणः अरोगः कुण्डली चक्री विक्रम यूर्जितधासनः शब्दातिकः शब्दतः शिशिरश्चर्वरीकरः अक्रूर पेशलो दक्षो दक्षिणः क्षमिणां वरः ऋद्रोत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तो दुष्कृतिः पुण्यो दुःस्वप्रणाशनः वीरः रक्षः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा गिरिजोऽद्यादिशोदिजः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गरः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधारनिलयो पुष्पहासप्रजागरः ऊर्ध्वर सत्त्वचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत्राप्राणजीवनः सत्त्वम् तत्र विवेकात्मा जन्ममुच्चुजरातिगः भूर्भुवस्वस्थरुस्तारसविता प्रवितामहः यज्ञो यज्ञपदिह्यज्ञा यज्ञाङ्गोयज्ञवाहनः यज्ञवृद्धज्ञ कृत्यज्ञे यज्ञभृत्यज्ञसाधनः यज्ञान्तकृ एव च आत्मयो निःस्वयं जातो वैखानः सामगायनः देवकीनन्दन स्रष्टाक्षितीश पापनाशनः शङ्ख बृन्नन्दकी तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः इति माली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गणीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गणीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु कीर्तनी कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् था सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् य इदम् श्रुणुयान् नित्यम् यश्चापि परिकीर्तयेत् न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त वा गो क्षत्रियो विजयी भवेत् वैश्यो वैश्यभरदवृद्धस्य क्षुद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चास्वमाप्नुयात् कामानवाप्नुयात् कामी प्रजासी चाप्रियाप्रिया भक्तिमान्यः सदोत्थाय शुचिस्तज्जतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् न भयम् क्वराप्नोति वीर्यम् तेजश्च विन्दति भवत्य रोगोद्युगिमान् भररूपगुणान्वितः रोगाक्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपणः दुर्गाण्यतितरस्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा यातिर्ब्रह्मसनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्ममृत्युजराव्याधिभयम् नैवोपजायते इवं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः नक्रोधो न नलोभोना न लो भो नाशुभामतिः भवन्ति कृतवृण्याणाम् भक्तानां पुरुषोत्तमे द्यौतचन्द्राष्ट नक्षत्राखं दिशो भूर्महोदधिः स्वासुरेवस्य वीर्येण विधतानि महात्मनः ससुरासुरगन्धर्वम् सयक्षोरजराक्षसम् जगत्पशे वर्ततेदम् कृष्णस्य स इन्द्रियाणि मनोबुद्धिस्तत्त्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरश्च्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमम् चेदम् जयन् योगो ज्ञानम् तथा साङ्ख्यम् विद्याः शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुम् वहद्भूतम् पृथग्भूतान्य निर्कषः स्त्रीलोकान् व्याप्य भूतात्मा भूक्ते विश्वभुवन् व्ययः इमं तवम् भगवतो विष्णो व्यासेन कीर्तितम् परेद्य इच्छेत् पुरुष श्रेयत् प्राप्तुम् सुखानि च विश्वेश्वरमयम् देवं जगत् प्रभुवव्ययम् भजन्ति ये पुष्कराक्षम् लते यान्ति पराभवम् ले यान्ति पराभवम् उन्नम इति अर्जुनोवाच तद्वत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्दन श्रीभगवानुवाच यो व्योमाम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यासम्वाच वासनाद् वासुदेवस्य भुवनत्रयम् सर्वभूतनिवासोऽ वासुदेव नमोस्तु ते वासुदेव नमोस्तुतोन्नम इति ुवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरो वाच श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेधि रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने राम नाम वरान नमो नम इति ब्रह्मोवाच नमोत्रनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोनुवाहने सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्भ्रुवानी निर्मतिं श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जनाः पर्युभासते तेषां नित्याभियुक्तानां योगक्षेमम् अहम्यहम् परित्राणाय राधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताभिषण्णा शिथिराश्च भीता घोरेषु च व्याधिषु संकीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायति समर्पयामि